ॐ नमो भगवते धन्वन्तरये नमः। सर्वरोगविनाशाय नमः। अमृतकलशहस्ताय नमः। वैद्यराजाय नमो नमः। धन्वन्तरिं देवदेवं सर्वलोकहिते रतम् आरोग्यं सुखसम्पत्तिं देहि मे करुणानिधे। श्रीधन्वन्तरये नमः। रोगशोकविनाशिनी आयुर्बलं यशः सौख्यं देहि देव दयानिधे। अमृतं देवहस्तस्थं जीवनं लोकपालकं सर्वव्याधिविनाशाय धन्वन्तरिं नमाम्यहम्। शङ्खचक्रधरं देवं पीताम्बरसुशोभितम् औषधज्ञाननिलयं धन्वन्तरिं भजाम्यहम्। त्रैलोक्यनाथं देवेशम् आरोग्यप्रददायकं भक्तानां दुःखनाशाय धन्वन्तरिं नमोऽस्तुते। सर्वरोगहरं शान्तं दिव्यतेजो विराजितम् अमृतानन्ददातारं वन्दे वैद्येश्वरं प्रभुं। देहि मे स्वास्थ्यसम्पत्तिं देहि मे जीवनं सुखं देहि मे भयमुक्तिं च धन्वन्तरि नमोऽस्तुते। करुणासागरं देवं रोगपीडानिवारणं भक्तरक्षाकरं नित्यं वन्दे धन्वन्तरिं प्रभुं। दिव्यौषधिपतिं देवम् अमृतस्य निधिं प्रभुं सर्वदुःखप्रशमनं धन्वन्तरिं नमाम्यहम्। ॐ ह्रीं धन्वन्तरये नमः। जीवनामृतदायकं व्याधिनाशकरं देवं भजामि करुणाकरम्। सर्वभयहरं शान्तं सर्वपीडानिवारणम् आयुर्वेदप्रदीपं तं धन्वन्तरिं नमाम्यहम्। अमृतधारिणं देवं पीयूषपूर्णकलशम् आरोग्यसुखदातारं वन्दे विष्णुस्वरूपिणं। रोगानशेषान् हर मे दुःखशोकविनाशय आरोग्यं मे प्रयच्छ त्वं धन्वन्तरि नमोऽस्तुते। वैद्यनाथं जगन्नाथं भक्तचित्तप्रकाशकं जीवनशक्तिदातारं धन्वन्तरिं नमाम्यहम्। सर्वरोगविनाशाय सर्वसौख्यप्रदायकं धन्वन्तरि कृपां कुरु रक्ष रक्ष नमोऽस्तुते। ॐ नमो भगवते धन्वन्तरये नमः। सर्वरोगविनाशाय नमः। अमृतकलशहस्ताय नमः।
वैद्यराजाय नमो नमः। धन्वन्तरिं देवदेवं सर्वलोकहिते रतं, आरोग्यं सुखसम्पत्तिं देहि मे करुणानिधे। श्रीधन्वन्तरये नमः। रोगशोकविनाशिनी, आयुर्बलं यशः सौख्यं देहि देव दयानिधे। अमृतं देवहस्तस्थं जीवनं लोकपालकं, सर्वव्याधिविनाशाय धन्वन्तरिं नमाम्यहम्। शङ्खचक्रधरं देवं पीताम्बरसुशोभितम्, औषधज्ञाननिलयं धन्वन्तरिं भजाम्यहम्। त्रैलोक्यनाथं देवेशम् आरोग्यप्रददायकं, भक्तानां दुःखनाशाय धन्वन्तरिं नमोऽस्तु ते। सर्वरोगहरं शान्तं दिव्यतेजो विराजितम्, अमृतानन्ददातारं वन्दे वैद्येश्वरं प्रभुं। देहि मे स्वास्थ्यसम्पत्तिं, देहि मे जीवनं सुखं, देहि मे भयमुक्तिं च धन्वन्तरि नमोऽस्तु ते। करुणासागरं देवं रोगपीडानिवारणं, भक्तरक्षाकरं नित्यं वन्दे धन्वन्तरिं प्रभुं। दिव्यौषधिपतिं देवम् अमृतस्य निधिं प्रभुं, सर्वदुःखप्रशमनं धन्वन्तरिं नमाम्यहम्। ॐ ह्रीं धन्वन्तरये नमः। जीवनामृतदायकं व्याधिनाशकरं देवं भजामि, करुणाकरं सर्वभयहरं शान्तं, सर्वपीडानिवारणम् आयुर्वेदप्रदीपं तं धन्वन्तरिं नमाम्यहम्। अमृतधारिणं देवं पीयूषपूर्णकलशम्, आरोग्यसुखदातारं वन्दे विष्णुस्वरूपिणम्। रोगानशेषान् हर मे, दुःखशोकविनाशय, आरोग्यं मे प्रयच्छ त्वं धन्वन्तरि नमोऽस्तु ते। वैद्यनाथं जगन्नाथं भक्तचित्तप्रकाशकं, जीवनशक्तिदातारं धन्वन्तरिं नमाम्यहम्। सर्वरोगविनाशाय सर्वसौख्यप्रदायकं धन्वन्तरि कृपां कुरु, रक्ष रक्ष नमोऽस्तु ते। ॐ नमो भगवते धन्वन्तरये नमः। सर्वरोगविनाशाय नमः। अमृतकलशहस्ताय नमः। वैद्यराजाय नमो नमः। धन्वन्तरिं देवदेवं सर्वलोकहिते रतं, आरोग्यं सुखसम्पत्तिं देहि मे करुणानिधे। ॐ
श्रीधन्वन्तरये नमः रोगशोकविनाशिनी आयुर्बलं यशः सौख्यं देहि देव दयानिधे अमृतं देवहस्तस्थं जीवनं लोकपालकं सर्वव्याधिविनाशाय धन्वन्तरिं नमाम्यहम् शङ्खचक्रधरं देवं पीताम्बरसुशोभितम् औषधज्ञाननिलयं धन्वन्तरिं भजाम्यहम् त्रैलोक्यनाथं देवेशम् आरोग्यप्रददायकं भक्तानां दुःखनाशाय धन्वन्तरिं नमोऽस्तु ते सर्वरोगहरं शान्तं दिव्यतेजो विराजितम् अमृतानन्ददातारं वन्दे वैद्येश्वरं प्रभुं देहि मे स्वास्थ्यसम्पत्तिं देहि मे जीवनं सुखं देहि मे भयमुक्तिं च धन्वन्तरि नमोऽस्तु ते करुणासागरं देवं रोगपीडानिवारणं भक्तरक्षाकरं नित्यं वन्दे धन्वन्तरिं प्रभुं दिव्यौषधिपतिं देवम् अमृतस्य निधिं प्रभुं सर्वदुःखप्रशमनं धन्वन्तरिं नमाम्यहम् ॐ ह्रीं धन्वन्तरये नमः जीवनामृतदायकं व्याधिनाशकरं देवं भजामि करुणाकरम् सर्वभयहरं शान्तं सर्वपीडानिवारणम् आयुर्वेदप्रदीपं तं धन्वन्तरिं नमाम्यहम् अमृतधारिणं देवं पीयूषपूर्णकलशम् आरोग्यसुखदातारं वन्दे विष्णुस्वरूपिणं रोगानशेषान् हर मे दुःखशोकविनाशय आरोग्यं मे प्रयच्छ त्वं धन्वन्तरि नमोऽस्तु ते वैद्यनाथं जगन्नाथं भक्तचित्तप्रकाशकं जीवनशक्तिदातारं धन्वन्तरिं नमाम्यहम् सर्वरोगविनाशाय सर्वसौख्यप्रदायकं धन्वन्तरि कृपां कुरु रक्ष रक्ष नमोऽस्तु ते ॐ नमो भगवते धन्वन्तरये नमः सर्वरोगविनाशाय नमः अमृतकलशहस्ताय नमः वैद्यराजाय नमो नमः धन्वन्तरिं देवदेवं सर्वलोकहिते रतं आरोग्यं सुखसम्पत्तिं देहि मे करुणानिधे श्रीधन्वन्तरये नमः रोगशोकविनाशिनी आयुर्बलं यशः सौख्यं देहि देव दयानिधे अमृतं देवहस्तस्थं जीवनं लोकपालकं सर्वव्याधिविनाशाय धन्वन्तरि
त्रैलोक्यनाथं देवेशम् आरोग्यप्रददायकं भक्तानां दुःखनाशाय धन्वन्तरिं नमोऽस्तु ते। सर्वरोगहरं शान्तं दिव्यतेजो विराजितम् अमृतानन्ददातारं वन्दे वैद्येश्वरं प्रभुं। देहि मे स्वास्थ्यसम्पत्तिं देहि मे जीवनं सुखं देहि मे भयमुक्तिं च धन्वन्तरि नमोऽस्तु ते। करुणासागरं देवं रोगपीडानिवारणं भक्तरक्षाकरं नित्यं वन्दे धन्वन्तरिं प्रभुं। दिव्यौषधिपतिं देवम् अमृतस्य निधिं प्रभुं सर्वदुःखप्रशमनं धन्वन्तरिं नमाम्यहम्। ॐ ह्रीं धन्वन्तरये नमः। जीवनामृतदायकं व्याधिनाशकरं देवं भजामि करुणाकरम् सर्वभयहरं शान्तं सर्वपीडानिवारणम् आयुर्वेदप्रदीपं तं धन्वन्तरिं नमाम्यहम्। अमृतधारिणं देवं पीयूषपूर्णकलशम् आरोग्यसुखदातारं वन्दे विष्णुस्वरूपिणं। रोगानशेषान् हर मे दुःखशोकविनाशय आरोग्यं मे प्रयच्छ त्वं धन्वन्तरि नमोऽस्तु ते। वैद्यनाथं जगन्नाथं भक्तचित्तप्रकाशकं जीवनशक्तिदातारं धन्वन्तरिं नमाम्यहम्। सर्वरोगविनाशाय सर्वसौख्यप्रदायकं धन्वन्तरि कृपां कुरु रक्ष रक्ष नमोऽस्तु ते। ॐ नमो भगवते धन्वन्तरये नमः। सर्वरोगविनाशाय नमः। अमृतकलशहस्ताय नमः। वैद्यराजाय नमो नमः। धन्वन्तरिं देवदेवं सर्वलोकहिते रतम् आरोग्यं सुखसम्पत्तिं देहि मे करुणानिधे। श्रीधन्वन्तरये नमः। रोगशोकविनाशिनी आयुर्बलं यशः सौख्यं देहि देव दयानिधे। अमृतं देवहस्तस्थं जीवनं लोकपालकं सर्वव्याधिविनाशाय धन्वन्तरिं नमाम्यहम्। शङ्खचक्रधरं देवं पीताम्बरसुशोभितम् औषधज्ञाननिलयं धन्वन्तरिं भजाम्यहम्। त्रैलोक्यनाथं देवेशम् आरोग्यप्रददायकं भक्तानां दुःखनाशाय धन्वन्तरिं नमोऽस्तु ते। सर्वरोगहरं शान्तं दिव्यतेजो विराजितम् अमृतानन्ददातारं वन्दे
प्रभुं देहि मे स्वास्थ्यसम्पत्तिं देहि मे जीवनं सुखं देहि मे भयमुक्तिं च धन्वन्तरि नमोऽस्तु ते करुणासागरं देवं रोगपीडानिवारणं भक्तरक्षाकरं नित्यं वन्दे धन्वन्तरिं प्रभुं दिव्यौषधिपतिं देवम् अमृतस्य निधिं प्रभुं सर्वदुःखप्रशमनं धन्वन्तरिं नमाम्यहम् ॐ ह्रीं धन्वन्तरये नमः जीवनामृतदायकं व्याधिनाशकरं देवं भजामि करुणाकरम् सर्वभयहरं शान्तं सर्वपीडानिवारणम् आयुर्वेदप्रदीपं तं धन्वन्तरिं नमाम्यहम् अमृतधारिणं देवं पीयूषपूर्णकलशम् आरोग्यसुखदातारं वन्दे विष्णुस्वरूपिणं रोगानशेषान् हर मे दुःखशोकविनाशय आरोग्यं मे प्रयच्छ त्वं धन्वन्तरि नमोऽस्तु ते वैद्यनाथं जगन्नाथं भक्तचित्तप्रकाशकं जीवनशक्तिदातारं धन्वन्तरिं नमाम्यहं सर्वरोगविनाशाय सर्वसौख्यप्रदायकं धन्वन्तरि कृपां कुरु रक्ष रक्ष नमोऽस्तु ते ॐ नमो भगवते धन्वन्तरये नमः सर्वरोगविनाशाय नमः अमृतकलशहस्ताय नमः वैद्यराजाय नमो नमः धन्वन्तरिं देवदेवं सर्वलोकहिते रतम् आरोग्यं सुखसम्पत्तिं देहि मे करुणानिधे श्रीधन्वन्तरये नमः रोगशोकविनाशिनी आयुर्बलं यशः सौख्यं देहि देव दयानिधे अमृतं देवहस्तस्थं जीवनं लोकपालकं सर्वव्याधिविनाशाय धन्वन्तरिं नमाम्यहम् शङ्खचक्रधरं देवं पीताम्बरसुशोभितम् औषधज्ञाननिलयं धन्वन्तरिं भजाम्यहम् त्रैलोक्यनाथं देवेशम् आरोग्यप्रददायकं भक्तानां दुःखनाशाय धन्वन्तरिं नमोऽस्तु ते सर्वरोगहरं शान्तं दिव्यतेजो विराजितम् अमृतानन्ददातारं वन्दे वैद्येश्वरं प्रभुं देहि मे स्वास्थ्यसम्पत्तिं देहि मे जीवनं सुखं देहि मे भयमुक्तिं च धन्वन्तरि नमोऽस्तु ते करुणासागरं देवं रोगपीडानिवारणं भक्तरक्षाकरं नित्यं
देवम् अमृतस्य निधिं प्रभुं सर्वदुःखप्रशमनं धन्वन्तरि नमाम्यहम्। ॐ ह्रीं धन्वन्तरये नमः। जीवनामृतदायकं व्याधिनाशकरं देवं भजामि करुणाकरं सर्वभयहरं शान्तं सर्वपीडानिवारणम् आयुर्वेदप्रदीपं तं धन्वन्तरिं नमाम्यहम्। अमृतधारिणं देवं पीयूषपूर्णकलशम् आरोग्यसुखदातारं वन्दे विष्णुस्वरूपिणम्। रोगानशेषान् हर मे दुःखशोकविनाशय आरोग्यं मे प्रयच्छ त्वं धन्वन्तरि नमोऽस्तु ते। वैद्यनाथं जगन्नाथं भक्तचित्तप्रकाशकं जीवनशक्तिदातारं धन्वन्तरिं नमाम्यहम्। सर्वरोगविनाशाय सर्वसौख्यप्रदायकं धन्वन्तरि कृपां कुरु रक्ष रक्ष नमोऽस्तु ते। ॐ नमो भगवते धन्वन्तरये नमः। सर्वरोगविनाशाय नमः। अमृतकलशहस्ताय नमः। वैद्यराजाय नमो नमः। धन्वन्तरिं देवदेवं सर्वलोकहिते रतं आरोग्यं सुखसम्पत्तिं देहि मे करुणानिधे। श्रीधन्वन्तरये नमः। रोगशोकविनाशिनी आयुर्बलं यशः सौख्यं देहि देव दयानिधे। अमृतं देवहस्तस्थं जीवनं लोकपालकं सर्वव्याधिविनाशाय धन्वन्तरिं नमाम्यहम्। शङ्खचक्रधरं देवं पीताम्बरसुशोभितम् औषधज्ञाननिलयं धन्वन्तरिं भजाम्यहम्। त्रैलोक्यनाथं देवेशम् आरोग्यप्रददायकं भक्तानां दुःखनाशाय धन्वन्तरिं नमोऽस्तु ते। सर्वरोगहरं शान्तं दिव्यतेजो विराजितम् अमृतानन्ददातारं वन्दे वैद्येश्वरं प्रभुं। देहि मे स्वास्थ्यसम्पत्तिं देहि मे जीवनं सुखं देहि मे भयमुक्तिं च धन्वन्तरि नमोऽस्तु ते। करुणासागरं देवं रोगपीडानिवारणं भक्तरक्षाकरं नित्यं वन्दे धन्वन्तरिं प्रभुं। दिव्यौषधिपतिं देवम् अमृतस्य निधिं प्रभुं सर्वदुःखप्रशमनं धन्वन्तरि नमाम्यहम्। ॐ ह्रीं धन्वन्तरये नमः। जीवनामृतदायकं व्याधिनाशकरं
आरोग्यसुखदातारं वन्दे विष्णुस्वरूपिणं। रोगानशेषान् हर मे दुःखशोकविनाशय। आरोग्यं मे प्रयच्छ त्वं धन्वन्तरि नमोऽस्तु ते। वैद्यनाथं जगन्नाथं भक्तचित्तप्रकाशकं जीवनशक्तिदातारं धन्वन्तरिं नमाम्यहम्। सर्वरोगविनाशाय